तयाय धावते तत्तनाम प्रतये नमः। नमः सहमानाय विद्याधीन अव्याधीनीनं पतये नमः। नमो निसंगिने कुकुभायस्तिनानं पतये नमः। नमो निचेरवे पुनिजयायारण्याय पतये नमः। रुद्रं पुष्पतिम् अभिषिञ्चयामि। नमो वञ्चते परिवञ्चते स्नायूनां पतये नमः। नमो निसंगिने ईसुधीमते तक्षणाय पतये नमः। नमो शिकायिभ्यो जिज्ञासभ्यो मुञ्चानाय पतये नमः। नमो श्रीमद्भो नक्तजनदभो विक्रीणां पतये नमः। रुद्रापुष्पतये विसिञ्चयामि। नमो ऊषीमते गिरिजयाय कुलञ्चा पतये नमः। नमो ईशुमद्भो धन्यादिभ्यश्च भो नमः। आदन्नेभ्यो पतितधानेभ्यश्च भो नमः। अयच्छद्भोश्च सत्सद्भावो भो नमो नमः। रुद्रापुष्पतये विसिञ्चयामि। नमो सभाभ्यासभापतिभ्यश्च भो नमो नमः। शेषेताभ्यश्च प्रतिभ्यश्च भो नमो नमः। नमो अव्याधीनीनां विधिध्यन्तेभ्यश्च भो नमः। नमः गणानाभ्यश्चित्तहृदिभ्यश्च भो नमो नमः। रुद्रापुष्पतये विसिञ्चयामि। नमो गणेभ्यो गणपतिभ्यश्च भो नमो नमः। नमो व्रतेभ्यो व्रतिपतेभ्यश्च भो नमः। नमो गृहासेभ्यो गृहपतिभ्यश्च भो नमो नमः। विरूपेभ्यो विश्वरूपेभ्यश्च भो नमो नमः। रुद्रापुष्पतये विसिञ्चयामि। नमः साभद्भो नमः। सेनाभ्यो सेनाधिपतिभ्यश्च भो नमः। नमः रथेभ्यो रथपतिभ्यश्च भो नमो नमः। रुद्रापुष्पतये विसिञ्चयामि। नमः तक्तेभ्यो रथकारेभ्यश्च भो नमः। नमः कुलालेभ्यो कर्मरेभ्यश्च भो नमः। निषदेभ्यो पुष्पिञ्जेभ्यश्च भो नमः। शनिभ्यो मृगयुभ्यश्च भो नमो नमः। रुद्रापुष्पतये विसिञ्चयामि। नमो श्रभ्यो सभापतिभ्यश्च भो नमः। नमो भवाय च रुद्राय च नमः। सर्वाय च पशुपतये च नमः। नीलग्रीवाय च श्रीकण्ठाय च नमो नमः। रुद्रापुष्पतये विसिञ्चयामि। अविरम्भकं ददामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव वन्दनात् मृत्युर्मुक्ते मामृतात्। रुद्रं पशुपतिम् अभिषिञ्चयामि। अं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। रुद्रं पशुपतिम् अभिषिञ्चयामि। रुद्रं पशुपतिम् अभिषिञ्चयामि। ॐ नमः व्रजाय च नमः श्रभ्यो सपतिभ्यश्च भो नमः। नमो भवाय च रुद्राय च नमः। सर्वाय च पशुपतये च नमः। नीलग्रीवाय च श्रीकण्ठाय च नमो नमः। रुद्रापुष्पतये विसिञ्चयामि। नमः कपर्दिने च गुप्तकेशाय च नमः। सहस्राक्षाय च शतधन्वने च नमो नमः। गिरीशयाय च दिव्यविष्टाय च नमः। मृडुष्टमाय च सुमते च नमो नमः। रुद्रापुष्पतये विसिञ्चयामि। नमो ह्रस्याय च वामनाय च नमो नमः। बृहते च वसीयते च नमो नमः। वृद्ध्याय च सवृद्धे च नमोग्राय च प्रमथाय च नमो नमः। रुद्रापुष्पतये विसिञ्चयामि। नमः आसवेताभिराय च नमो नमो शीघ्राय च शीघ्राय च नमो नमः। उर्माय च दम्मन्नाय च नमः। नदेयाय च दिव्याय च नमो नमः। रुद्रापुष्पतये विसिञ्चयामि। नमो ज्येष्ठाय च कनिष्ठाय च नमः। पूर्वजाय चापरजाय च नमः। मध्यमाय च चापगलभाय च नमः। जघन्याय च बुध्नाय च नमो नमः। रुद्रापुष्पतये विसिञ्चयामि। नमः देशोभ्यो पतिभश्च भो नमो नमः। यम्याय च स्खेम्याय च नमः। सत्याय चावसन्नाय च नमः। उर्वज्याय च खल्याय च नमो नमः। रुद्रापुष्पतये विसिञ्चयामि। नमो वन्याय च कक्षाय च नमः। श्रव्याय च प्रतिसव्याय च नमः। आसुसेना चासुसेनाय च नमः।
सुराय चापभेदिने च नमो नमः रुद्रावसुपतये विसिञ्चयामि नमो बिल्मिने च कवर्तिने च नमो बुल्मिने च बुल्थिने च नमः श्रुत्याय च श्रुतसेनाय च नमः दुन्दुभ्याय च हन्नाय च नमो नमः रुद्रावसुपतये विसिञ्चयामि ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनम् मृत्युर्मुक्षे मामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनम् मृत्युर्मुक्षीयमामृतात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् नागेन्द्रोहाराय त्रिलोचनाय भस्मङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय तस्मै नकाराय नमः शिवाय नमः शिवाय भोले नमः शिवाय हर हर भोले नमः शिवाय नमः शिवाय भोले नमः शिवाय हर हर भोले नमः शिवाय हर हर भोले नमः शिवाय मंदाकिनी सोलीला चंदन चर्चिताय नंदीश्वर ब्रह्मथ नाथ महेश्वराय मंदार पुष्प बहु पुष्प सुपूजिताय तस्मै मकाराय नमः शिवाय नमः श्रीदत्ताय च प्रमाध्याय च नमः श्रीसुशीलाय च स्वयनाय च नमो नमः कपर्दिने च पुलस्तये च नमः हिरण्याय च प्रबध्याय च नमो नमः रुद्रावसुपतये विसिञ्चयामि नमो वज्राय च ज्येष्ठाय च नमः स्वल्पाय च गृह्याय च नमः हृदयाय च निसेव्याय च नमः दट्टाय च गहरिष्ठाय च नमो नमः रुद्रावसुपतये विसिञ्चयामि ॐ नमः सस्काय च हरिताय च नमो नमः नमः कपर्दिने च नमो नमः नमः सेव्याय च स्किल्लाय च नमो नमः रुद्रावसुपतये विसिञ्चयामि नमः असंख्याता सहस्रारी चे रुद्र अभिभूम्यमहं तेषां सहस्रयोजनेव धन्यानि तन्मतिः रुद्रावसुपतये विसिञ्चयामि अस्मिन् महर्तर्कन्नरेऽस्मिन् भवादिः तेषां सहस्रयोजनेव धन्यानि तन्मतिः रुद्रावसुपतये विसिञ्चयामि नीलग्रीवासिति कण्ठादीपगुं रुद्र उपस्थितः तेषां सहस्रयोजनेव धन्यानि तन्मतिः रुद्रावसुपतये विसिञ्चयामि ये वीक्षिषु सस्मिञ्जना नीलग्रीवा विलोहितः तेषां सहस्रयोजनेव धन्यानि तन्मतिः रुद्रावसुपतये विसिञ्चयामि ये भूतानावभिदिशे ततो विशिक्षाय कपर्दिने तेषां सहस्रयोजनेव धन्यानि तन्मतिः रुद्रावसुपतये विसिञ्चयामि एव धनपतिरक्षाणाम् ऐलप्रिता अयुधः तेषां सहस्रयोजनेव धन्यानि तन्मतिः रुद्रावसुपतये विसिञ्चयामि ये तीर्थानि प्रचलन्ति श्रीकाहन्तानि सङ्गिनः तेषां सहस्रयोजनेव धन्यानि तन्मतिः रुद्रावसुपतये विसिञ्चयामि ये तीर्थानि प्रचोरन्ति श्रीकाहस्तानि सङ्गिनः तेषां सहस्रयोजनेव धन्यानि तन्मतिः रुद्रावसुपतये विसिञ्चयामि त्र्यम्बकं यजामहे
सुगंधिक पुष्टिवर्धनम् उर्वारुकमिव वन्दनात् मृत्युर्मुक्तियममृतात् रुद्रावसुपतये विसिञ्चयामि यजामहे सुगंधिक पुष्टिवर्धनम् उर्वारुकमिव वन्दनात् मृत्युर्मुक्तियममृतात् रुद्रावसुपतये विसिञ्चयामि यजामहे सुगंधिक पुष्टिवर्धनम् उर्वारुकमिव